अथ भाग्यासूक्तम्। ओम प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्भगं पूषणं ब्रह्मनस्पतिं प्रातःसोममुत रुद्रगुंभुवेमा प्रातर्जितं भगमुग्रगुंभुवेम वयं पुत्रमदितेर्योगिधर्ता आध्रश्चिद्यं मन्यमानस्तुरश्चिद्राजा चिद्यं भगं भक्षीत्याह भगप्रणेतर्भगसत्यराधो भगेमां धियमुदवदतन्नः भगप्रणोजनयगोभिरश्वैर्भगप्रणुभिर्नुवन्तस्याम उदेदानी भगवन्तस्यामोद प्रपृत उदमध्येहन्नाम् उतोदितामघवन् सूर्यस्य वयम् देवानागुम् सुमतौ स्याम भग एव भगवागुम् अस्तु देवास्तेन वयम् भगवन्तः स्याम तन्त्वा भग सर्वैज्यो हविमिसनो भगपुर एता भवेह समध्वरा योषसो न मन्त्रधिग्रावे वशुचये पदाय अर्वाचीनम् वसुविधम् भगन्नोरथमिवाश्वावाचिन आवहन्तु अश्वावतीर्गोमतीर्न उषासो वीरवती सदमुच्छन्तु भद्राः घृतम् दुहाना विश्वतः प्रपीना यूयम् पात स्वस्तिभिः सदा नः यो माग्ने भागिनकुम् सन्तमथा भागम् जिकीर्षति अभागमग्ने तम् कुरु मामग्ने भागिनम् कुरु ॐ शान्ति शान्ति शान्तिः।